गजाननस्तोत्रम् नमस्ते गजवक्त्राय गजाननसूरुपिणे पराशरसुतायैव वत्सलासुनवे नमः व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दवासिने नमः रजसा सृष्टिकर्ते ते सत्वत्तःपालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनिनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येधुना कृत्स्नन् जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति इति श्रीगजाननस्तोत्रं सम्पूर्णम्